नमस्कारः मित्राणि, शुभसन्ध्या। शिक्षकदिवसस्य अपि शुभाभिनन्दनानि। अद्य वयं भाषाशिक्षणाय यानि चत्वारि कौशलानि सन्ति तेषां विषये सम्प्रति चर्चां कुर्मः। अद्यतन वीडियो किञ्चित् दीर्घकायं भविष्यति, यतोहि अत्र वयं चतुर्णां कौशलानां विषये चर्चा। अत्र श्रवणकौशलविषये विस्तृतरूपेण चर्चा भविष्यति, भाषणविषये, पठनविषये, लेखनविषये सर्वेषु विषयेषु चर्चा भविष्यति। अतः किञ्चित् दीर्घकालं भविष्यति, अतः भवन्तः पूर्णरूपेण वीडियो अन्तिमपर्यन्तं पश्यन्तु। अहमत्र प्रत्येकस्य अंशस्य विषये अत्र उपस्थापयामि। यदि कुत्रचित् संशयः भवति चेत् कामेण्ट् बाक्स् मध्ये पृच्छन्तु। यदि भवन्तः अन्तिमं पर्यन्तं पश्यन्ति तर्हि भवन्तः पुनः अन्य वीडियो दर्शनस्य आवश्यकता एव न भविष्यति। अस्तु, इदानीम् आरम्भं कुर्मः एव। भाषाशिक्षणस्य चतुर्णां कौशलानां विषये जानीमः। इतः पूर्वं वयं संस्कृतभाषायाः महत्त्वं पुनश्च शिक्षण उद्देश्यविषये दृष्टवन्तः। यदि भवन्तः तत् सर्वं न दृष्टवन्तः, ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा द्रष्टुम् अर्हन्ति। वयं प्रतिदिनं प्रातःकाले सायंकाले पठामः। प्रातःकाले पेपर् 2 मध्ये संस्कृतं पठामः, पुनश्च सायं 7 पेपर् 1 मध्ये गतदिने रीजनिङ्ग् पठितवन्तः। अद्य सायं 7 वयं जनरल् नालेज् पुनश्च करेण्ट् अफेर् विषये पठामः। तस्यापि लिङ्क् इदानीम् अस्माकं चैनल् मध्ये उपलब्धः अस्ति। अस्माकम् एतद् वीडियो अनन्तरं तद् वीडियो 7 साक्षात् एव चलिष्यति, तदपि भवन्तः तत्र द्रष्टुम् अर्हन्ति। इदानीं पश्यामः, चतुर्णां कौशलानां विषये जानीमः। भाषाशिक्षणाय सर्वदा चतुर्णां कौशलानाम् एव प्रयोगः सर्वत्र भवति। सा या कापि भाषा भवतु, सा मातृभाषा भवतु, सा कन्नडभाषा भवतु, सा वैदेशिकी भाषा भवतु, इङ्ग्राजी भवतु, चैना भाषा भवतु, प्रत्येकभाषा पठनाय अध्ययनाय सम्पूर्णविश्वे चतुर्णां कौशलानाम् एव प्रयोगः भवति। अतः एतानि कौशलानि मनोविज्ञानी कौशलानि वर्तन्ते। कानि तानि चत्वारि कौशलानि? ते भवन्ति: प्रारम्भिककौशलं भवति श्रवणं, द्वितीयं कौशलम् अस्ति भाषणं, तृतीयं कौशलम् अस्ति पठनम्, अन्ते आगच्छति चतुर्थं कौशलं भवति लेखनम्। अतः एतेषां चतुर्णां कौशलानामेव सर्वत्र प्रयोगः भवति। अर्थात् प्रथमे कौशले भाषणं श्रवणम् आगच्छति, द्वितीये भाषणं, तृतीये पठनं, चतुर्थे लेखनम्। इदानीं पश्यामः, भाषा मुख्यतः द्विधा भवति। अस्माकं या भाषा अस्ति सा भाषा द्विधा भवति। एका अस्ति लिखितभाषा, अन्य एका भवति मौखिकभाषा। कुत्रचित् अपि पुस्तकेषु अपि भाषा त्रिविधा इति अपि वदन्ति। तत्र ते साङ्केतिकभाषामपि स्वीकुर्वन्ति, किन्तु सामान्यरूपेण वयं परीक्षासु यदि प्रश्नः आगच्छति चेत् लिखितुं शक्नुमः। भाषा द्विधा: लिखितभाषा, मौखिकभाषा। तत्र पुनः मौखिकभाषा अपि द्विधा भवति। तत्र मौखिकभाषायाम् अस्माकं श्रवणकौशलस्य विकासः भवति, पुनश्च भाषणकौशलस्य विकासः भवति। मौखिकभाषाद्वारा श्रवणकौशलस्य विकासः भवति, पुनश्च भाषणकौशलस्य। किन्तु लिखितभाषाद्वारा पठनकौशलस्य विकासः भवति, पुनश्च लेखनकौशलस्य विकासः भवति। अत्र भवन्तः द्रष्टुम् अर्हन्ति लिखितलेखनं। मौखिकभाषाद्वारा श्रवण भाषणकौशलस्य विकासः, लिखितभाषाद्वारा पठनलेखनकौशलस्य विकासः भवति। भाषाविषये किञ्चित् वयम् इदानीं पश्यामः। भाषाणां कथम् अस्माकं पाठनीयं। यदा कदापि वयं भाषां पाठयामः, यदि भाषा ऊर्ध्वगतिं कदा गच्छति, यदा वयम् एतेषां चतुर्णां सोपानानां पालनं कुर्मः। यदि प्रारम्भिकसमये वयं श्रवणं कुर्मः, कश्चन बालः अस्ति प्रारम्भिकसमये भाषां शृणोति, अग्रे भाषणे अर्थात् वाक्यव्यवहारं करोति, वदति, द्वितीयसोपाने, तृतीयसोपाने पठति, चतुर्थसोपाने यदि लिखति, अनेन क्रमेण यदि सः भाषाम् अध्ययनं करोति तर्हि सः ऊर्ध्वगतिं प्राप्नोति। भाषाक्षेत्रे विकासः कदा आगच्छति? यदा भाषणदक्षता आगच्छति, तदा एव भाषाक्षेत्रे स्वयं दक्षता आगच्छति। अर्थात् ऊर्ध्वगतिः कदा भवति? यदा कश्चन एवं रूपेण यदि गच्छति, यथा प्रारम्भिकसमये प्रथमे सोपाने श्रवणं करोति भाषायाः, यथा लघुबालः अस्ति, बाल्यकाले शृणोति केवलं। यदा सः लघु भवति तदा माता पिता वदन्ति, माता पिता एतत् सर्वं शब्दं वदतु इति वदन्ति। अतः सः प्रारम्भिकसमये शृणोति, अतः श्रवणं प्रथमं कौशलं। द्वितीयमस्ति भाषणं।
अर्थात द्वितीयसोपाने सः किं करोति, मातृभाषाविषये वदामि अहं, द्वितीयसोपाने सः मातृभाषां वदति एव, पिता माता भगिनी एतत् वदति। अग्रिमसोपाने सः किं करोति, लिखति। स यद् वदति तद् न लिखति, स वर्णं लिखति, तत्र सः भिन्नं लिखति, अ आ हर्षै दीर्घै हर्षौ दीर्घौ एकम् एकं वर्णं सः लिखति, पठति, क्षम्यतां प्रारम्भिकसमये पठति, पठित्वा तृतीयसोपाने पठति, चतुर्थसोपाने लिखति। अतः भाषाशिक्षणाय यदि एतेषां चतुर्णां सोपानानां यदि वयं पालनं कुर्मः तर्हि भाषा अवश्यम् ऊर्ध्वगतिं गच्छति। किन्तु भाषा कदा अधोगतिम् आगच्छति, यदा वयं लेखनात् आरम्भं कुर्मः, श्रवणं प्रति गच्छामः। यथा इङ्ग्राजीभाषां पश्यन्तु, इङ्ग्राजीभाषा व्यवहारः विद्यालयेषु भवति, तत्र तु शिक्षकः आङ्ग्लभाषया न वदति, अतः छात्रः आङ्ग्लं न शृणोति। द्वितीये भवति न वदति, यदा न शृणोति तदा अपि न वदति, अतः न शृणोति न वदति, अतः पठितुम् अपि समर्थः न भवति, यतोहि सः वर्णः न जानाति, अतः पुस्तकमपि न पठति। अतः चतुर्थसोपाने सः प्रारम्भं करोति लेखनम्। इङ्ग्राजीभाषायां प्रारम्भिकसमये सः ए बी इत्यादि सर्वं सः लेखनस्य प्रारम्भं करोति। येन कारणेन तस्य भाषाक्षेत्रे गति तथा न भवति, अतः स अधोगतिं गच्छति। आङ्ग्लभाषा भारते बालाः प्रथमकक्षातः पठन्ति 10वीं कक्षापर्यन्तम् अनिवार्यविषयरूपेण, किन्तु ते आङ्ग्लभाषाद्वारा पञ्चवाक्यानि वक्तुं समर्थाः न भवन्ति। अतः भाषायाः ऊर्ध्वगतिः कदा आगच्छति, यदा वयं चतुर्णां सोपानानां पालनं कुर्मः। प्रथमे सोपाने श्रवणं, द्वितीये भाषणं, तृतीये पठनं, चतुर्थे लेखनम्। एवं क्रमेण यदि गच्छामः चेत् अवश्यम् अस्माकं भाषाक्षेत्रे दक्षता आगमिष्यति। अग्रे पश्यामः, भाषायाः आवश्यकता किमर्थमस्ति। भाषायाः आवश्यकता भवति विचारग्रहणं, विचार अभिव्यक्ति। प्रारम्भिकलक्ष्यमस्ति विचारग्रहणं कुर्मः भाषाद्वारा, पुनश्च विचार अभिव्यक्ति अर्थात् भावनायाः अभिव्यक्तिम् अपि वयं कुर्मः। अतः अस्माकं कृते भाषायाः आवश्यकता भवति। पुनरेकवारं वदामि, विषयग्रहणं पुनश्च भावप्रकटनाय भाषायाः आवश्यकता भवति। पूर्वम् उक्तवान्, भाषा द्विधा अस्ति, मौखिकभाषा, लिखितभाषा। मौखिकभाषा भवति ध्वनियुक्तं भाषा, मौखिकभाषा भवति। ध्वनियुक्तभाषा भवति मौखिकभाषा। ध्वनियुक्त का भाषा, एकमस्ति श्रवणं, द्वितीयं भाषणं। लिपियुक्तभाषा पठनं, अत्र किञ्चित् वर्णस्य परिवर्तनं कुर्मः। हाँ, लिपियुक्तभाषा भवति पठनं पुनश्च लेखनम्। अर्थात् लिपियुक्तभाषा भवति पठनं लेखनं, पुनश्च ध्वनियुक्तभाषा भवति श्रवणं भाषणम्। अतः अनेन क्रमेण भाषायाः ग्रहणं भवति, पुनश्च अभिव्यक्तिः भवति। पुनः किञ्चित् संक्षेपेण अत्र स्पष्टतां कृत्वा गच्छामि। भावग्रहणाय, विषयग्रहणाय सोपानद्वयं श्रवणं पठनं, विषय अभिव्यक्तिनिमित्तं भाषणं लेखनम् उपयुक्तं सोपानं भवन्ति। पुनः अस्ति ध्वनियुक्तं भाषा भवति श्रवणं भाषणं, लिपियुक्त भवति पठनं लेखनम्। अग्रे पश्यामः। इदानीं वयं श्रवणकौशलविषये चर्चां कुर्मः। यतोहि प्रथमं सोपानम् अस्ति श्रवणकौशलम्, अतः श्रवणकौशलविषये अत्र चर्चां वयं प्रारम्भं कुर्मः। श्रवणकौशलं भाषायाः प्राथमिककौशलम् अस्ति। जानीमः वयं सर्वे एव, भाषायाः भाषाशिक्षणस्य प्रथमकौशलं भवति श्रवणकौशलं। श्रवणे सः केवलं विषयं शृणोति। श्रवणकौशलस्य विकासाय कानिचन साधनानि अपि सन्ति। यतोहि सः शृणोति, अतः विषयं श्रोतुम् अपि कानिचन साधनानि सन्ति। यथा गुरुमुखात्, परिवारसदस्यानां मुखात्, आकाशवाणी अर्थात् रेडियोतः, दूरवाणीतः, ध्वनिमुद्रणयन्त्रतः, ध्वनिविस्तारकयन्त्रतः। एतस्मात् एव सः स्वस्य श्रवणकौशलस्य विकासं करोति। अतः अनेन माध्यमेन छात्राणां श्रवणकौशलस्य विकासः भवति। वयमपि यथा उत्कलीयाः छात्राः कथं हिन्दीभाषां ज्ञातवन्तः, अर्थात् वयं प्रतिदिनं चलचित्रं दृष्ट्वा अर्थात् दूरदर्शनं दृष्ट्वा, यूट्यूब् तः वीडियो दृष्ट्वा एव अस्माकं हिन्दीभाषाज्ञानम् अभवत्। तत्
तस्य कारणं किम् आसीत्? अस्माकं श्रवणे दक्षता आसीत्। यः कोऽपि भवतु, कश्चन ओडिशातः कार्यं कर्तुं चेन्नैनगरं गच्छति अथवा केरलनगरं गच्छति। केरलनगरे सः मलयालं भाषा एकमासाभ्यन्तरे जानाति। कथं जानाति? न सः परिवारसदस्याः तत्र ये भवन्ति अथवा मित्राणां मुखात् तां भाषां श्रुत्वा श्रुत्वा सः तस्मिन् भाषाक्षेत्रे सम्पूर्णरूपेण दक्षः भवति। अतः श्रवणकौशलम् अत्यन्तम् आवश्यकं भवति भाषाशिक्षणाय। अग्रे पश्यामः। लघुबालानां कृते किं कुर्मः? माध्यमिकस्तरे अस्माकं किं करणीयं श्रवणकौशलस्य विकासाय? श्रवणकौशलस्य विकासाय प्राथमिकस्तरे शिशुगीतानि, अभिनयगीतानि, हास्यवीरकथा इत्यादि वक्तव्या। यथा प्राथमिकस्तरे अर्थात् लघुबालाः सन्ति, तेषां कृते वयं किं कुर्मः? संस्कृतं पाठयामः चेत् शिशुगीतानि अर्थात् शिशूनां कृते यद् गीतं भवति, अर्थात् मम माता देवता भवतु, पुनश्च चटक चटक रे चटक, एतत् सर्वं गीतं शिशुगीतानि लघुबालानां कृते अभिनयेन यदि पाठयामः, पुनश्च हास्यवीरकथा यदि वदामः, महापुरुषाणां कथा भवतु अथवा तथैव शक्तिमान् यथा भवति तथैव यदि किमपि वीराणां विषये यदि कथां वदामः संस्कृतेन, ते श्रोतुम् अधिक इच्छुकाः भवन्ति, येन तेषां श्रवणकौशलस्य विकासः भवति। माध्यमिकस्तरे अर्थात् षष्ठी सप्तमी अष्टमी स्तरीय छात्राणां कृते किं कर्तुं शक्नुमः? शिक्षकः तस्मिन् क्षेत्रे करुण वीर हास्य कथा इत्यादि श्रावयितुं तत्र समर्थः भवति। अतः तस्मिन् क्षेत्रे माध्यमिकस्तरे ये छात्राः भवन्ति तेषां कृते वयं करुणवीरकथा अर्थात् राजानां विषये, यथा दशकुमारचरितस्य एकां कथां भवतु अथवा पञ्चतन्त्रस्य एका कापि कथा भवतु, एवं यदि एकमेकं कथां यदि तेषां कृते वयं श्रावयामः तर्हि तेषां श्रवणकौशलस्य विकासं निश्चयेन भवति एव। पुनश्च उद्देश्यम् अस्माकं किम् अस्ति? छात्राणां श्रवणकौशलस्य विकासस्य उद्देश्यं किं भवति? पूर्वं ये उत्कलीयाः सन्ति ते दूरदर्शनं दृष्ट्वा एव तेषां हिन्दीभाषादक्षता वृद्धिः भवति। केचन बङ्गालीजनाः अपि सन्ति, यथा बालेश्वर भद्रक इत्यादिषु स्थानेषु अपि केचन बङ्गालीजनाः सन्ति। बङ्गालीजनाः तु न सन्ति, तत्र उत्कलीयाः सन्ति, किन्तु ते बङ्गालीजनानां प्रभावेण तेषां भाषां श्रुत्वा, तेषां गीतानि श्रुत्वा ते अपि बङ्गालीभाषाम् अवगच्छन्ति, केचन जनाः अपि वदन्ति। अतः अस्माकम् उद्देश्यं किम् अस्ति? श्रवणकौशलस्य विकासस्य उद्देश्यं किम् अस्ति? छात्राः सरलं शुद्धं च संस्कृतं वक्तुं समर्थाः भवेयुः। अर्थात् यदि ते सम्यक् रूपेण यदि वयं तान् श्रावयामः, गीतानि भवतु कथा भवतु, तर्हि ते अवश्यं सरलं शुद्धं च संस्कृतेन वक्तुं समर्थाः भवन्ति। पुनश्च सरले संस्कृते अपि स्वस्य भावं प्रकटनाय अपि ते प्रयासं कुर्वन्ति। एतदेव अस्माकम् एकं लक्ष्यम् अस्ति, उद्देश्यम् अस्ति। अग्रे अस्ति छात्राणां मानसिकविकासः भवति। यदि वयं सरलेन संस्कृतेन तेषां कृते बोधयामः तर्हि तेषां मानसिकविकासः अपि भवति। श्रवणकौशलद्वारा मानसिकविकासः अपि जनानां भवति। छात्राः नूतनशब्दान् अर्थान् अपि जानन्ति, तेषां शब्दकोशस्य बुद्धिः भवति। यः उत्तमरूपेण शृणोति सः प्रत्येकं शब्दं शृणोति, येन कारणेन सः नूतनशब्दान् यदा शृणोति तस्य अर्थं ज्ञातुम् इच्छति। अतः अनेन तस्य शब्दकोशस्य ज्ञानं स्वयमेव वर्धनं भवति। शिक्षां प्रति तेषाम् आग्रहं वर्धते, तेषाम् उच्चारणे शुद्धता आगच्छति। अर्थात् किं भवति? इतोपि तेषां शिक्षाक्षेत्रे तेषां किं भवति? आग्रहः वर्धते। यदा कश्चन नूतनशब्दं पश्यति, नूतनशब्दस्य श्रवणात् परं सः किं करोति? विषये पठितुम् इच्छति। पुनश्च भाषाक्षेत्रे अपि तस्य शुद्धता स्वयमेव आगच्छति। अनन्तरं वादविवादेन छात्रः स्वविचारान् तर्कान् समुचितरूपेण शैल्या प्रकटयितुं समर्थः भवति। पुनश्च सः प्रत्येकस्य विषयस्य सारांशं प्रत्येकस्मिन् विषये विचारेण स्वस्य विचारं डिबेट् माध्यमेन भवतु, भाषणमाध्यमेन भवतु, यत्र कुत्रापि प्रकटयितुं समर्थः भवति। लघु उदाहरणं दत्त्वा अत्र अग्रे गच्छामि। यदि कश्चन बालः तेलुगुभाषां जानाति नाम केवलं वक्तुं समर्थः अस्ति,
तर्हि यदि सः अन्यत्र गच्छति चेत् केवलं सः तेलुगुगीतानि श्रुत्वा चलचित्राणि दृष्ट्वा तेलुगुभाषां सः ज्ञातवान्। इदं तेलुगुभाषां ज्ञात्वा सः किं करोति, यदि आन्ध्रप्रदेशं गच्छति तत्र सः तेलुगुभाषायाः व्यवहारं कृत्वा स्वस्य विचारान् प्रकटयितुं समर्थः भवति। एवमेव एतदेव आसीत् भाषाशिक्षणस्य प्रथमकौशलस्य केचन अंशाः, महत्त्वपूर्ण अंशाः। अग्रे वयं पश्यामः इतोपि एकं महत्त्वपूर्णं वाणीसम्बन्धी अंशः। अस्माकं या वाणी अस्ति सा चतुर्षु भागेषु विभक्ता अस्ति। ऋग्वेदे एतस्मिन् विषये किञ्चित् लिखितम् अस्ति, चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गृहा त्रीणि निहिता नेङ्गयन्ति तुर्यं वाचो मनुष्या वदन्ति। अर्थात् वाणी विषये अत्र लघुरूपेण संक्षेपेण अत्र उल्लिखित अस्ति। क्षम्यतां, अस्माकं यत् वाणी अस्ति, या वाणी अस्ति सा वाणी भवति चतुर्विधा। एका अस्ति परा, पश्यन्ति, मध्यमा, वैखरी। एवं प्रकारेण अस्माकं वाणी चतुर्षु भागेषु विभक्तः भवति। परा इति शब्दस्य किम् अर्थमस्ति? परा भवति मनुष्यस्य प्रथमम् अंशः। वाणेः प्रथमः अंशः भवति एव परा। एतद् हृदये एव सृष्टिः भवति। वयं हृदये एव भगवतं स्मरामः, हृदयेन एव स्वः अस्माकं स्वस्य भावनां भगवतः समीपे प्रकाशयाम। भगवान् यदा वयं स्मरामः भगवतं, ईश्वरं यदा स्मरामः तदा वयं मुखम् उद्घाट्य सर्वत्र न वदामः, कदाचित् हृदयात् एव वदामः। सा वाणी एव भवति परावाणी। अर्थात् ईश्वरं प्रति यद् वयं भावनां प्रेषयामः, ईश्वरीयवाणी भवति एव परा। अग्रे अस्ति पश्यन्ति। पश्यन्ति अस्ति द्वितीयसोपाने। एतद् भवति पठनं पुनश्च भाषणकौशलस्य एव अन्तर्भुक्तः भवति। वाणीसन्दर्भात् अपि प्रश्नाः आगच्छन्ति। द्वितीय अस्ति पश्यन्ति। पश्यन्ति किं करोति? कर्ता कर्म क्रियाम्, अर्थात् एकं चित्रं स्वस्य सविधे पश्यति एव, स्वस्य पुरतः एकं चित्रं पश्यति। चित्रं दृष्ट्वा स किञ्चित् चिन्तयति, सा एव वाणी भवति पश्यन्ति। चिन्तयति अर्थात् एकं किमपि हृदये आगच्छति। अग्रे अस्ति मध्यमा। इदानीं मनुष्यः चित्रं दृष्ट्वा, कर्ता कर्मम् इत्यादिं दृष्ट्वा मनात् यद् निष्कासयति, यद् वक्तुम् इच्छति, सा वाणी यदा कण्ठपर्यन्तम् आगच्छति, तदा हृदयात् कण्ठपर्यन्तं यदा आगच्छति तदा एव सा वाणी भवति मध्यमा। इदानीं पर्यन्तं भाषा अस्माकम् अत्र मौखिका एव अस्ति, वाणी अस्माकं प्रकटितं न जातं। वाणी कदा प्रकटितं भवति? वैखारी इति स्थाने। अर्थात् अस्माकं मुखनिःसृता या वाणी अस्ति सा भवति वैखारी। वैखरीद्वारा अस्माकं किं भवति? न भाषायाः प्रकटनं भवति। प्रारम्भिकसमये परा, द्वितीये पश्यन्ति, तृतीये मध्यमा, चतुर्थे वैखरी। किञ्चित् स्पष्टतां कृत्वा अग्रे गच्छामि। परा इति अर्थं भवति हृदयात् सृष्टि भावनायाः परिप्रकाशनं। परिप्रकाशनं कदा भवति? यदा सः चित्रं दृष्ट्वा, स्वस्य पुरतः एकं चित्रं पश्यति, कर्ता कर्म इत्यादि यदा सः पश्यति तदा एव भाषायाः सृष्टिः भवति, वाणेः सृष्टिः भवति। अनन्तरं कण्ठपर्यन्तं यदा आगच्छति तदा भवति मध्यमा। यदा वाणी प्रकाशितं भवति तदा भवति वैखारी। एवं प्रकारेण अस्माकं वाणेः अपि चत्वारि सोपानानि सन्ति। तत् सोपानमपि बहु गुरुत्वपूर्णमेव भवति। तस्मात् सन्दर्भात् प्रतिवर्षम् ओषष्टि मध्ये अपि प्रश्नः आगच्छति। अतः किञ्चित् ध्यानेन सह एव तद् भागं पश्यन्तु। अत्यावश्यकस्थाने तद् स्क्रीन्शाट् अपि स्वीकुर्वन्तु। अग्रिमं कौशलम् अस्ति भाषणकौशलं। भाषाशिक्षणाय द्वितीयं कौशलं भवति अस्माकं भाषणकौशलं। पुनश्च भाषणम् अस्ति किम्? एका कला वर्तते। अत्र किं भवति? वक्ता यः अस्ति क्रमबद्धतया सुसमृद्धतया स्वविचारान् प्रकटयति। अत्र कर्ता किं करोति? स्वस्य क्रमबद्धतया सुसमृद्धतया स्वस्य विचारान् पुरतः एव, कस्यचित् पुरतः अथवा कुत्रचित् एव प्रकटयति। अतः जनानां भाषाकौशलस्य विकासाय वयं विद्यालयस्तरे सम्भाषणशिबिराणाम् आयोजनं कर्तुं शक्नुमः। वर्णात्मकशब्दानां भाव अभिव्यक्तिः भवति मौखिकम्। अर्थात् वर्णरूपेण यत् किमपि लिखितम् अस्ति तस्य एव प्रकाशनं, ध्वनिद्वारा प्रकाशनं भवति मौखिकम्। अर्थात् शब्दानाम्, अर्थात् शब्दद्वारा वर्णरूपेण यदि लिखितम् अस्ति
तद् यदा वयं शब्देन प्रकाशनं कुर्मः तदा एव सा भवति भाव अभिव्यक्ति वा मौखिकभाषा। भाषणकौशलस्य अनेन विकासं भवति। एतद् वाक्यं भवन्तः किञ्चित् स्मरणे स्थापयन्तु। वर्णात्मकशब्दानां भाव अभिव्यक्ति का भवति इति प्रश्नः कदाचित् भवितुम् अर्हति। अतः एतत् सर्वे किञ्चित् स्मरणे स्थापयन्तु। वर्णात्मकशब्दानां भाव अभिव्यक्ति भवति मौखिकभाषा। एतदासीत् भाषणकौशलस्य काञ्चन सामान्यांशः। अग्रे पश्यामः भाषणकौशलस्य उद्देश्यं किम् अस्ति, अथ कथं वयं भाषणकौशलस्य विकासं कुर्मः। भाषणकौशलस्य विकासाय प्रारम्भिकसमये स्वरवर्णानां व्यञ्जनवर्णानां च स्पष्टतया भाषणम् अस्माकं करणीयम्। अतः यदा कदापि वयं यः कोऽपि वदति तस्य भाषणं यदा वयं शृणुमः तदा अस्माकं तत्र ध्यानं दातव्यं, सः स्वरव्यञ्जनवर्णयोः व्यवहारं कथं करोति इति। पुनश्च अल्पप्राण महाप्राणयोः भेदं प्रदर्श्य भाषणं। यथा अल्पप्राण कश्चन शब्दः अस्ति, वर्णः अस्ति, पुनश्च महाप्राणयुक्त कश्चन वर्णः अस्ति। अतः उभयोः वर्णयोः वयं भेदं प्रदर्श्य भाषणं दद्मः। अर्थात् अल्पप्राणे यथा कालः गच्छति तथैव यदि वयं महाप्राणयुक्तवर्णे यदि दद्मः तेनापि भाषणम् अस्माकं रुचिकरं न भवति। गद्यपद्ययोः गत्यानुगुणं भाषणं केचन जनाः सन्ति, अहमपि एकः अस्मि, गद्यं यथा पाठयन्ति पद्यमपि तथैव पाठयन्ति। अर्थात् पद्यम् अर्थात् एकं सुभाषितं श्लोकं गद्यरूपेण एव पद्यं पठन्ति। अतः अस्माकं तत्र ध्यानं दातव्यं, गद्यपद्य उभयोः मध्ये प्रभेदं प्रदर्श्य एव पाठनं, येन छात्राणां मौलिकविकासः भवितुम् अर्हति। ते गद्यपद्ययोः भेदं जानन्ति। अग्रिमः अस्ति रसानुगुणं भाषणम् आरोह अवरोह क्रमसम्पादनम्। अस्माकं भाषणं तथैव भवेत् यत् आरोह अवरोह पद्धतिद्वारा प्रत्येकं विषयं प्रारम्भिकसमये उपसंस्थाप्य एव यदि भाषणं कुर्मः चेत् बहु सम्यक् भवति। अग्रे अस्ति भावानुगुणं समुचितभाषायाः उपयोजनं। यथा अस्माकं जनानां भावनायाः प्रकाशनं भवति तथैव भाषायाः अपि अस्माकं व्यवहारः करणीयः। पर्याप्तकण्ठस्वरेण भाषा सम्पादनं। श्रोतॄणां यथा भावः आगतो भवति तथैव भाषणदाने प्रेरणाप्रदानं भवति। यदा श्रोतारः नाम श्रोतुं किमपि इच्छन्ति अतः तेषां मनं दृष्ट्वा ते कथं किं श्रोतुम् इच्छन्ति, कीदृशः विषयः तत्र आवश्यकः अस्ति, एतत् सर्वम् अस्माकं तत्र दृष्ट्वा यदि अस्माकं भाषणं भवति तर्हि छात्राः जनाः अपि उत्तमरूपेण पश्यन्ति, शृण्वन्ति। अतः विराम अर्धविराम अनुगुणं भाषणम्। अन्तिमम् अस्ति विराम अर्धविराम, अर्थात् यत्र विरामस्य आवश्यकता अस्ति तत्र विरामचिह्नम्, अर्थात् एकं क्षणं तिष्ठामः, यत्र अर्धविरामः अस्ति तत्र अर्धक्षणं स्थित्वा एव वदामः। अनेन अपि भाषणकौशलस्य सशक्ता भवति छात्राणाम्। एतदेव आसीत् भाषणकौशलसन्दर्भे। सम्प्रति भाषाशिक्षणस्य कौशलस्य एकं प्रमुखम् अंशं प्रति गच्छामः, यद् भवति पठनकौशलं। जानीमः पठनकौशलविषये। भाषाशिक्षणाय तृतीयं सोपानम् अस्ति पठनसोपानम्। अर्थात् भाषाशिक्षणाय तृतीयं सोपानम् अथवा तृतीयं कौशलं भवति पठनकौशलं। छात्राः श्रवण अपेक्षया पठनेन अधिकं ज्ञानं लभ्यते। ये छात्राः सन्ति ते श्रवण अपेक्षया अर्थात् ते यावत् शृण्वन्ति तावत् अधिकं यदि ते पठिष्यन्ति तेन तेषाम् अधिकं ज्ञानं लाभं भवति। अस्माकं पठनं यदस्ति तद् द्विविधमस्ति, सस्वरं पठनं पुनश्च मौनपठनं। वयं यत् पठामः तद् द्विविधं भवति, सस्वरं पठनं पुनश्च मौनपठनं। सस्वरपठने स्वरयन्त्रस्य मुखस्य च उपयोगात् परिश्रमः अधिकः भवति, मौनपठनेन परिश्रमः स्वल्पः भवति। संशयः नास्ति, यदि कश्चन मुखम् उद्घाट्य बहु दीर्घस्वरेण अधिककालं पर्यन्तं कः अपि पठितुं न अर्हति। अतः सर्वदा शिक्षकाः अपि कक्षायां वदन्ति भवन्तः मौनेन पठन्तु, मौनेन उपविशन्तु। अर्थात् यथा ओडिया भाषा वदन्ति पूरा सैलेंट ହେଇକି ରହିବା, अतः ओडिया नास्ति मध्ये आङ्ग्लभाषां प्रविशति। अतः किं भवति, यदा छात्राणां मानसिकविकासः कदा भवति, यदा ते मौनपठने अधिकं ध्यानं प्रयच्छन्ति। मौनपठनेन अपि परिश्रमः अपि अधिकः न भवति। मौनपठनाय छात्राणां कृते अत्यन्तम् आवश्यकं, येन ते दीर्घकालपर्यन्तं विषयं स्वस्य स्मृतिपटले सर्वदा संस्थापयितुं समर्थाः भवन्ति। पठनकौशलस्य विकासः अथवा पठनकौशलस्य उद्देश्यं किम् अस्ति,
अर्थबहगहनपूर्वकं पठनाय अवकाशप्रकल्पनम्। हाँ, अत्र सामान्य टङ्कणत्रुटिः जातः। अर्थ अवगहनपूर्वकम्, अवगहन अर्थात् अर्थं ज्ञात्वा। अत्र आकार अर्थ अवगहन इति स्थाने ग स्थाने आकार आगच्छत् अस्ति, अतः शुद्धतां किञ्चित् कुर्मः। अत्र अर्थ अवगहनपूर्वकं पठनाय अस्माकम् अवकाशप्रकल्पनं, यथा ते अर्थं ज्ञात्वा पठिष्यन्ति तदर्थम् अस्माकं प्रयासः सर्वदा करणीयम्। उचितस्वरेण पठनीयं। सम्यक् स्वरेण यदि पठामः इतोपि सम्यक् भवति, यतोहि यदि स्वरं विना पठामः, पद्यं पाठयामः, गद्यरूपेण पाठयामः, छात्राः कदापि श्रोतुं न इच्छन्ति। अतः सर्वदा अस्माकं तत्र ध्यानं भवेत्, यथा उचितस्वरेण अस्माकं पाठनीयम्। अविच्छिन्नतया पठनं, कुत्रचित् विच्छिन्नता न भवेत् तथैव अपि पाठनं भवेत् अस्माकं। विविधभाषागतचिह्नानि दृष्ट्वा पठनकौशलं सम्पादनं। पुनश्च यानि यानि अस्माकं चिह्नानि सन्ति, पठन नाम भाषागतचिह्नानि, विरामचिह्न, अर्धविरामचिह्न, एतत् सर्वं दृष्ट्वा अपि अस्माकं पाठनकौशलं सम्पादनीयं। पाठनमपि त्रिषु भागेषु विभक्तं भवति, यथा अवबोधपठनम् अर्थात् विषयम् अवगत्य पठनम्, अवगम्य पठनं भवति अवबोधपठनं। यन्त्रवत् पठनं, क्षिप्रगत्या पठनं। यः क्षिप्रगत्यां पठति, यथा न्यूस् पेपर् पठन्ति जनाः यदा न्यूस् पेपर् पठन्ति तदा केवलं विषयान् क्षिप्रगत्या पठित्वा गच्छन्ति, अतः तादृशं पठनं भवति यन्त्रवत् पठनम् इति भवति। आख्यरिकपठनं भवति अर्थं ज्ञात्वा, यथा अक्षरम् अस्ति एकमेकम् अक्षरं दृष्ट्वा पठनं भवति आख्यरिकपठनं। पुनश्च अस्ति पठनकौशलस्य विकासाय अपि त्रयः विधयः सन्ति। ते भवन्ति, क्षम्यतां, ताः वर्तन्ते वर्णमालाविधि, शब्दशिक्षणविधि, वाक्यशिक्षणविधि। यथा श्रवणं, भाषणं, पठनं, लेखनम् अस्माकं 4 सोपानानि सन्ति, तथैव अत्रापि वर्णमालाविधि, शब्दशिक्षणविधि, वाक्यशिक्षणविधि एवं प्रकारेण त्रयः विधयः वर्तन्ते। यथा बालः, लघुबालः यदा साक्षात् तु वाक्यं पठितुं न आरम्भं करोति, अतः स प्रारम्भिकसमये वयं तेषां कृते किं कुर्मः, अ इति वर्णस्य ज्ञानं दद्मः। अनन्तरम् अ इति शब्दं व्यवहारं कृत्वा अ इति वर्णं व्यवहारं कृत्वा एकस्य शब्दस्य निर्माणाय वदामः। अन्तिमकाले वाक्यशिक्षणाय वयं तं प्रेरयामः। अग्रे अस्ति अन्तिमं कौशलं, यथा भाषाशिक्षणस्य सर्वाधिककठिनकौशलमपि भवति लेखनकौशलं। लेखनकौशलविषये एव सामान्यरूपेण चर्चां कुर्मः। इदानीं पर्यन्तं प्रथमत्रिषु कौशलेषु वयं ज्ञातवन्तः, इदानीं चतुर्थकौशलं भवति लेखनकौशलं। वाचिकक्रियायाः वर्णरूपम् एव भवति लेखनं। वाचिकक्रिया अर्थात् वयं यद् वदामः तस्य वर्णरूपमेव भवति लेखनं। भाषायाः स्थिररूपप्रदानम् एव लेखनं। या भाषा वयं वदामः, कदाचित् सा भाषा, यथा अहं वदामि, अत्र मम ध्वनि, अहं यद् वदामि तत्तु अत्र लिखितरूपेण न भवति, अतः तद् कदाचित् रेकार्डिङ्ग् इत्यस्य अपि आवश्यकं भवति। अतः किं वदति अत्र, भाषायाः स्थिररूपप्रदानम् एव भवति लेखनं। भाषां यदि वयं स्थिरं रूपं दातुम् इच्छामः तर्हि लेखनं तु अनिवार्यं भवति। मौखिकभाषा तात्कालिकी, लिखितं तु स्थायी भवति। अत्रापि संशयः नास्ति, यतोहि मौखिकं यदहं वदामि तत्तु एकक्षणाभ्यन्तरे एव अत्र समाप्तं भवति, अथवा 10 निमेषे अथवा 15 निमेषे एव आवश्यकता भवति। अतः लिखितभाषा किं भवति, स्थायी भवति, किन्तु मौखिकभाषा अस्थायी भवति। अतः किन्तु तत्सर्वं यदि वयम् एकस्यां पत्रिकायां विलिख्य स्थापयामः तर्हि तत्तु स्थायीरूपेण चिरकालं पर्यन्तं तिष्ठति एव। अग्रिमे अस्ति मौखिकशब्दानां रेखात्मकसङ्केतैः भाव अभिव्यक्तिः भवति लेखनं। यथा अहं पूर्वमेव उक्तवान्, भावप्रकटनाय यदि अस्माकं कश्चन मार्गः अस्ति तर्हि सर्वोत्तममार्गद्वयमेव भवति। एकं भवति भाषणं, द्वितीयम् अस्ति लेखनं। भाषणद्वारा अस्माकं विषयः चिरस्थायी न भवति, अतः वयं लेखनस्य उपरि निर्भरशीलाः भवामः। भाषाशिक्षणाय अपि केचन विधयः सन्ति, यथा माण्टेसरविधिः। माण्टेसरविधिमध्ये भवति, माण्टेसरमहोदय वदति, शिक्षणक्षेत्रे नेत्रयोः कर्णयोः च, अत्र कर्णायाः वत् कर्णयोः च, क्षम्यताम् अत्र किञ्चित् संशोधनं करोमि, कर्णयोः च हस्तयोः च प्रशिक्षणे बलम् ददात्। अर्थात् माण्टेसरविधिमध्ये
लेखनशिक्षणस्य एव पुनश्च कर्णयोः हस्तयोः च प्रशिक्षणे बलं ददाति। यथा एकं विषयं वदामि, उदाहरणमेकम् अत्र संस्थाप्य अग्रे गच्छामि। लेखन नेत्रकर्ण अर्थात् अहं किञ्चित् वदामि चेत् तद् भवन्तः सर्वे लेखितुम् इच्छन्ति तर्हि प्रारम्भिकसमये तद् भवन्तः नेत्रेण पश्यन्ति, कर्णद्वारा शृण्वन्ति, हस्तद्वारा लिखन्ति। अतः माण्टर् शेट्टी महोदय वदति किं लेखनकाले नेत्रकर्ण पुनश्च हस्तयोः प्रशिक्षणं बलं न दातव्यम् इति। रूपरेखानुकरणविधि। शिक्षकः फलके वा पुस्तिकायां वा अक्षराणां रूपानुसारं बिन्दून् स्थापयति। छात्राः अनुकूलनं कृत्वा पदानि वाक्यानि पूरयन्ति। संशयः नास्ति। विद्यालयं प्रति शिक्षकः गच्छति, तत्र गत्वा कक्षायां किमपि लिखति, तस्य अधभागे पुनः छात्रान् लेखितुं वदति। किमपि एकम् अथवा वाक्यद्वयं स्वस्य छात्राणां नोट्बुक् मध्ये लिखति, अनन्तरं सः वदति एतत् सर्वं पूरणाय छात्राः गृहकार्यं ददाति। तदपि अस्ति अस्माकं रूपरेखा अनुकरणविधिः। अर्थात् रूपं दृष्ट्वा सः लिखति। स्वतन्त्र अनुकरणविधिः। शिक्षकः फलके वा पुस्तिकायां च अक्षराणि लिखति, छात्राः तानि अक्षराणि दृष्ट्वा तेषाम् अधः तथैव लिखन्ति। माध्यमिकस्तरे अयं विधिः उपयुज्यते। कौन कहिछि ना शिक्षकः कृष्णफलके भवतु अथवा छात्राणां पुस्तिकायां भवतु किमपि अक्षरं लिखति। इदानीं छात्राः किं कुर्वन्ति, तानि अक्षराणि दृष्ट्वा तेषाम् अधोभागे एव लिखति। कदाचित् ये माध्यमिक अर्थात् प्राथमिकस्तरे पठितवन्तः ते एतत् सर्वं जानन्ति एव। अग्रिमे वयं किञ्चित् पश्यामः। उत्तमलेखानिमित्तम् अस्माकं त्रयः विधयः निर्दिष्टाः सन्ति। एकः अस्ति सुलेखः, द्वितीयमस्ति प्रतिलेखः, तृतीयमस्ति श्रुतलेखः। स्मरणे स्थापयन्तु। सुलेखः, सुलेखाय त्रयः विधयः सन्ति। एकमस्ति अनुलेखः, प्रतिलेखः, श्रुतलेखः। एतासु विषयेषु अर्थात् विधिषु एव लघुरूपेण उक्त्वा एव अहं कक्षाम् अत्र समापयामि। अनुलेखः। अनुलेखः अर्थात् शिक्षकः यत् लिखति तस्य अनुकरणं कृत्वा लेखः अनुलेखः। अर्थात् शिक्षकः कृष्णफलके लिखति रामः विद्यालयं गच्छति, तद् अनुगुणम् एव शिक्षकः स्वस्य टिप्पणीपुस्तिका मध्ये लिखति, तदेव भवति अनुलेखः। द्वितीयमस्ति प्रतिलेखः। पाठ्यपुस्तकात् अन्यस्मात् प्रतिदिनं कश्चित् भागं स्वलेखनपुस्तिकायां लेखितुं शिक्षकः छात्रान् निर्देशति, छात्राः तं लिखन्ति। प्रतिलेखे किं भवति, शिक्षकः छात्रान् वदति पुस्तकस्य एकं भागं पठितुं ददाति, एतत् पेसेज् अथवा पाराग्राफ् भवन्तः श्वः लिखित्वा आनयन्तु। अनेन क्रमेण अपि छात्राणां भाषाक्षेत्रे विकासः भवति। अग्रिमे अस्ति श्रुतलेखः। श्रुतलेखः भवति कश्चन कठिनः अंशः एव, यतोहि अत्र छात्राणां कृते बहु किमपि आवश्यकं भवति। अत्र प्रारम्भिकसमये शिक्षकः यद् वाक्यं वदति तद् वाक्यं छात्रः स्मरणे स्थापयति, स्मरणे स्थापनात् परं तद् वाक्यमेव पुस्तिकासु प्रकाशनं भवति। अतः एतद् आसीत् श्रुतलेखः। अनेन श्रुतलेखद्वारा अपि किं भवति, छात्राः सुन्दररूपेण लेखितुम् अर्हन्ति, शीघ्रमपि लेखनाय ते प्रयासं कुर्वन्ति। यतोहि अनुलेखे प्रतिलेखे तथा ते प्रयासं न कुर्वन्ति, किन्तु श्रुतलेखे शीघ्रलेखनस्य अभ्यासं कुर्वन्ति, पुनश्च श्रुत्वा लिखन्ति, अतः विषयः अपि तेषां स्मरणे भवति। अतः श्रुतलेखेन छात्राणां स्मरणशक्तेः विकासः निश्चयेन भवति। एतत् सर्वम् भाषाशिक्षणस्य चतुर्णां कौशलानां विषये, पुनश्च तेषाम् उद्देश्यं किम् आसीत् इत्यादि विषये वयं चर्चां विस्तृतरूपेण कृतवन्तः। यदि एतस्मिन् सन्दर्भे यदि कुत्रचित् कस्यचित् शङ्का भवति तर्हि कमेण्ट् बाक्स् मध्ये निश्चयेन पृच्छन्तु। वयं पुनः आगामि दिवसे मिलामः, तत्र वयं चर्चां कुर्मः माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वविषये। जानीमः अस्माकम् उत्कलमाध्यमिकस्तरे का संस्कृतस्य स्थितिः अस्ति इत्यादि सर्वेषु विषयेषु। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।